Vedic astrology is based on nine planets, namely the Sun, the Moon, the Mars, the Mercury, the Jupiter, the Venus, the Saturn, and the Rahu and Ketu. Actually, Sun is a star and Moon is a satellite. Rahu and Ketu are the points of intersection of solar and lunar orbits. These are in fact called solar and lunar nodes. But all these nine things are considered as planets in Vedic astrology. Sun is the main planet in Vedic astrology, and all forms of life on this earth owe their existence to Sun. So here is a mantra to invoke blessings of Sun God or Surya Deva. Suryashtakam. आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते सप्ताश्वरथमारूढं प्रचंडं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्म विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं ब्रह्मीं तं तेजपुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगत्कर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् इति श्री सूर्याष्टकं स्तोत्रं संपूर्णं श्रीकृष्णार्पणमस्तु श्री गुरुभ्यो नमः हरिः ओम्।